ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमाहात्म्यम् अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषेषु तमासीनमभिवाद्य महामतीं कथामृतरसास्वाद कुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभा सूताख्या हि कथासारं मम कर्णरसायनां। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवः क्रियते कथम्। इह घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणां। श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनां कृष्णप्राप्तिकरं शश्वत् साधनं तद्वदाधुना। चिन्तामरिणलोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभम्। सूत उवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं। भक्त्योघवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रास त्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम्। एतस्मादपरं किञ्चिन् मनः शुद्ध्यै न विद्यते। जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमान्। शुकं नत्वा वदन् सर्वे स्वकार्यकुशलाः सुराः कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयताम्। प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काचः क्व मरिन्महान्। ब्रह्मरातो विचार्यैवं तदा देवाञ्जहासः। अभक्तांस्तांश्च विज्ञाय न ददौष कथामृतम्। श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मितः। सत्यलोके तुलां बद्ध्वा तोलयत्साधनान्यजः। लघुन्यन्यानि जातानि गौरवेण इदं महत्। तदा ऋषिगणः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ। पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकं। सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं। शनकाद्यः पुरा प्रोक्तं नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणा। सप्ताहश्रवणविधिः कुमारस्तस्य भाषितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिस्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सूत उवाच
अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकम् शुकेन मम यत्प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वार ऋषयो मलाः सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदं कुमारा ऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोषि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणं नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुत्रचिच्छरमा मनः सन्तोषकारकं कलिना धर्ममित्रेण धरेयं बाधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिणो जीवा वराकाः कूटभाषिणः मन्दः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः पाखण्डनिरतः सन्तो विरक्तः सपरिग्रहः तरुणी प्रभुता गेहे श्यालको बुद्धिदायकः कन्या विक्रयिणो लोभात् दम्पतीनां च कल्कना आश्रमा यवनैरुद्धास्तीर्थानि सरितस्तथा देवता यतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदा वा नलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूलाद्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलेर्दोषान् पर्यटन्नवनीमः यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ती प्रबोधन्ती रुदती च तयोः पुरः दश दिक्षु निरीक्षन्ति रक्षितारं निजं वपुः वीज्यमाना शतस्त्रेभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूराद्गतः सोऽहं कौतुकेन तदन्तिकम् मां दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः बालोवाच भो भोः साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा हरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच काशी त्वं काविमौचेम नार्यः कः पद्मलोचनाः वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जरजरौ गङ्गाद्यः सरितश्चेमा मत्सेवार्थं समागताः तथापि न च मे श्रेयः सेविता यः सुरैरपि इदानीं शृणु मद्वार्तां सचितस्त्वं तपोधना वार्ता मे वितताप्यस्ति
तां सुत्वा सुखमावह उत्पन्ना द्रविणेशाहं वृद्धिं कर्णाटके गता क्वचित् क्वचिन् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोराकलेर्योगात् पाखण्डः खण्डिताङ्गका दुर्बलाहं चिरं याता पुत्राभ्यां सहमन्दताम् वृन्दावनं पुनः प्राप्य नवीने वसुरूपिणी जाताहं युवती सम्यक् श्रेष्ठरूपा तु साम्प्रताम् इमौ तु शयितावत्र श्रुतौ मे क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणीकस्मात् सुतौ वृद्धा विमौ कुतः त्रयाणां सहचारित्वात् द्वैपरित्यं कुतः स्थितं घटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वद योगनिधे धीमान् कारणं चात्र किं भवेत् नाद उवाच ज्ञानिनात्मनि पश्यामि सर्वमेतत्तवानघे न विषादस्त्वया कार्यो हरिष्यन्ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमूचे मुनीश्वरः नारद उवाच शृणुष्वावहिता बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साठ्यदुष्कर्मकारिणः इह सन्तो विषीदन्ति प्रहृष्यन्ति ह्यसाधवः दत्ते धैर्यं तु यो धीमान् स धीरः पण्डितोऽथवा अस्पृश्यानवलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते न त्वामपि श्रुतः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जरजरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नमा धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रैमौ ग्राहका भावान् न जरामपि मुञ्चतः किञ्चिदात्मा सुखेनेह प्रसुप्तिर्मन्यते नयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो यशुचिः कलिः प्रवृत्ते तु कलौ शर्व सारः कुत्र गतो महान् करुणापरेण हरिणाप्य धर्मः कथमीच्यते इमं मे संशयं छिन्दे तद्वाचा सुखितास्म्यहं नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यते यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दिष्टो दिग्विजये राज्ञा दीनवत्सरणं गतः न मया मारणीयोऽयं सारङ्ग इव सारभूक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातः स्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पदार्थाः संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथासारस्ततो गतः
अत्युग्रभूरिकर्माणो नास्तिकारौरवाजनाः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोध महालोभ तृष्णाव्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपःसारस्ततो गतः मनसश्चाजयाल्लोभात् दम्भात् पाखण्डसंश्रयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गताम् पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वस्तुसारः स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणाम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मदभाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं पराम् जयति जगति मायां यस्य कायादवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। स्वस्ति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत माहात्म्ये भक्तिनारदसमागमो नाम प्रथमोऽध्यायः। श्रीबालकृष्णचरणाय अर्पणमस्तु। हरिः ओं तत्सत्।